श्री गुरुचरण कमलेभ्यो नमः। कारक प्रकरणस्य कर्म संज्ञा विधायकम् अन्यतमं सूत्रं वर्तते। गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् अणिकर्तासनौ। इदं सूत्रम् अनेक पदात्मकं वर्तते। तत्र गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् इति षष्ठ्यन्तं पदम्, अणि इति लुप्तविभक्त्यन्तं पदम्, कर्ता इति प्रथमान्तं पदम्, सा इत्यपि प्रथमान्तं पदम्, लौ इति सप्तम्यन्तं पदम्। एवं अस्मिन् शास्त्रे बहूनि पदानि सन्ति। अस्मिन् शास्त्रे घटकतया प्रविष्टं प्रथमं पदं गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् इति समस्तमस्ति। समस्तत्वात् अत्र को विग्रहः कस्य समासः इति जिज्ञासाया अत्रोच्यते गतिश्च बुद्धिश्च प्रत्यवसानञ्च इति गति बुद्धि प्रत्यवसानानि। गति बुद्धि प्रत्यवसानानि अर्थो येषां ते गति बुद्धि प्रत्यवसानार्थाः शब्दः कर्म येषां ते शब्द कर्मणः अविद्यमानं कर्म येषां ते अकर्मकाः। अथ च गति बुद्धि प्रत्यवसानार्थश्च शब्द कर्मणाश्च अकर्मकाश्च इति गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाः तेषां गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् इति। अथ च अणि कर्ता इत्यत्रापि समासः वर्तते। अणौ कर्ताः इति अणि कर्ताः। अस्तु, साम्प्रतम् अस्मिन् शास्त्रे गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम् अस्मिन् पदे तत्र कर्म इति आगतम्। वारद्वयं कर्म इति आगतम्, शब्द कर्म अकर्म इति। साम्प्रतम् अस्मिन् शास्त्रे कर्मपदेन कस्य ग्रहणं कर्तव्यम्? यतो हि कर्मपदस्य कुत्रचित् कर्मकारकत्वं गृह्यते, कुत्रचित् कर्मपदेन क्रिया गृह्यते। अतः अस्मिन् शास्त्रे कर्मपदस्य कस्य बोधो भवति इति चेदुच्यते अस्मिन् शास्त्रे कर्मपदस्य कर्मकारकं ग्रह्णीयं, न तु कर्तृकर्मव्यतिहारे। अस्मिन् शास्त्रे यथा कर्मपदस्य क्रियापरत्वम् अंगीकृतं तथा अस्मिन् शास्त्रे कर्मपदेन क्रियापरकत्वं न अंगीकर्तव्यम्। यतो हि अस्मिन् किं बीजं यद् अस्मिन् शास्त्रे कर्मपदेन कर्मकारकस्य ग्रहणं कर्तव्यम्। अत्र बीजं किं चेदुच्यते तत्त्वबोधनिकारे यद् कर्मग्रहणसामर्थ्यात्। अस्मिन् शास्त्रे कर्मग्रहणसामर्थ्यादेव कर्मपदेन कर्मकारकत्वं ग्राह्यम्। यतो हि यदि कर्मशब्देन क्रिया एतादृशा अर्थः विवक्षिता स्यात् तर्हि सूत्रे शब्दस्य अर्थ पदात् पूर्वं ग्रहणं कर्तव्यम्। अर्थात् गति बुद्धि प्रत्यवसान शब्दार्थ अकर्मकाणाम् इत्येव भूयात्। एवं स्वीकार्ये सति शब्दार्थक धातूनां प्रयोगे एतादृशा अर्थः आगच्छति एव। अतः कर्मग्रहणस्य सूत्रे कर्मग्रहणसामर्थ्यात् अत्र ज्ञायते यत् कर्मपदस्य अत्र कर्मकारकत्वमेव ग्राह्यं, न तु क्रियात्वम्। साम्प्रतम् अत्र किञ्चित् अस्य सूत्रस्य पक्षद्वयं वर्तते। अस्मिन् शास्त्रे पक्षद्वयमस्ति। तत्र केचित् आचार्याः इदं सूत्रं नियमार्थम् इति मन्यन्ते, अपरे इदं सूत्रं विध्यर्थकम् इति मन्यन्ते। एतत् पक्षद्वयमपि अहम् अग्रे वक्ष्यामि। साम्प्रतम् अस्य सूत्रस्य को अर्थः इति विविधसायाम् अत्र मया उच्यते यद् गत्यर्थक धातूनां प्रयोगे, बुद्ध्यर्थक धातूनां प्रयोगे, भक्षणार्थक धातूनां प्रयोगे सूत्रे यद् प्रत्यवसानं तस्य अर्थः वर्तते भक्षणम्। अतः भक्षणार्थक धातूनां प्रयोगे, शब्द कर्मक धातूनां प्रयोगे, अकर्मक धातूनां प्रयोगे या अणन्त कर्ता तस्य अणन्त कर्म संज्ञा अनेन शास्त्रेण विधीयते। अथ च एवं प्रकारेण अर्थ
स्वीकारे सति कुत्रापि क्षति नास्ति। साम्प्रतं श्रीमद्भट्टोजी दीक्षितेन अस्य सूत्रस्य उदाहरणानि सिद्धान्तकौमुद्यां मूले प्रस्तुतानि। तच्च उदाहरणम् गत्यर्थकस्य उदाहरणं वर्तते। शत्रून् स्वर्गम् अगमयत्। इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य अडयन्त इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य वाक्यस्य अडयन्तवस्थायां वाक्यं किं स्यात् इति चेत् उच्यते शत्रवः स्वर्गम् अगच्छन् तान् श्रीहरि स्वर्गम् अगमयत्। अत्र अडयन्तवस्थायाः कर्ता वर्तते शत्रवः। तस्य अडयन्तवस्थायां प्रकृतसूत्रेण कर्मसंज्ञा विहिता। अतः तत्र कर्मसंज्ञायाः फलं भवति द्वितीया विभक्ति। अतः तत्र द्वितीयां कृत्वा शत्रून् स्वर्गम् अगमयत् इति वाक्यं निष्पद्यते। अथ च तत्र द्वितीयम् उदाहरणमस्ति ज्ञानार्थकस्य बुद्ध्यर्थकस्य। उदाहरणं प्रस्तुतं स्वान् वेदार्थम् अवेदयत्। अस्य इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य अडयन्तवस्थाया वाक्यं किं चेदुच्यते स्वे वेदार्थम् अविदुः। अस्य अडयन्तवस्थायाः वाक्यस्य कर्ता वर्तते स्वे। तस्य कर्तुः अडयन्तवस्थायां कर्मसंज्ञानेन सूत्रेण विधीयते येन स्वान् वेदार्थम् अवेदयन् इति वाक्यं निष्पद्यते। एवमेव श्रीमद्भट्टोजी दीक्षितेन भक्षणार्थकस्य उदाहरणं प्रस्तुतम् आस्यत् च अमृतं देवान्। इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य अडयन्तवस्थाया वाक्यं किं भवति इति चेत् उच्यते देवाः अमृतम् आसनन्। इदं वाक्यम् अडयन्तवस्थाया वर्तते। अत्र अडयन्तवस्थायाम् अत्र कर्ता वर्तते देवाः। अतः अडयन्तवस्थायाम् अत्र प्रकृतसूत्रेण देवाः अस्य कर्मसंज्ञा भवति येन अडयन्तवस्थाया वाक्यं भवति देवान् अमृतम् आसयत् श्रीहरिः। अथ च साम्प्रतं श्रीमद्भट्टोजी दीक्षितेन शब्दकर्मकस्य उदाहरणं प्रस्तुतं। शब्दकर्मकस्य उदाहरणं प्रस्तुतं वेदं वेदार्थं विधि अवेदयत्। तत्र किमस्ति अडयन्तवस्थाया वाक्यं वर्तते ब्रह्मः अर्थात् विधि वेदम् अध्ययत् तान् श्रीहरि वेदार्थम् अवेदयत्। अतः अडयन्तवस्थायाः कर्ता वर्तते विधि। तस्य अडयन्तवस्थाया प्रकृतसूत्रेण कर्मसंज्ञा भवति। अतः अत्र अपि द्वितीयां कृत्वा अडयन्तवस्थाया वाक्यं निष्पद्यते। अन्तिमे श्रीमद्भट्टोजी दीक्षितेन उदाहरणं प्रस्तुतम् अकर्मकस्य। उदाहरणमस्ति आस्यत् सलिले पृथ्वी। इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य इदं वाक्यम् अडयन्तवस्थाया वर्तते। अस्य अडयन्तवस्थाया किं वाक्यं स्यात् चेदवचने पृथ्वी सलिले आसत् तां पृथ्वीं श्रीहरिः आसयत्। अतः अत्रापि अडयन्तवस्थाया कर्ता वर्तते पृथ्वी। तस्य प्रकृतसूत्रेण कर्मसंज्ञा विधीयते। अतः आस्यत् सलिले पृथ्वी इति वाक्यमपि निष्पद्यते। साम्प्रतं तत्र भट्टोजी दीक्षितेन सा मे श्रीहरि गतिः एतादृशं वाक्यं श्लोके अन्तिमे लिखितं। तस्य प्रत्येकेन वाक्येन अन्वयः कर्तव्यः वर्तते। साम्प्रतम् अस्माभिः अस्य सूत्रस्य को अर्थः एवञ्च कानि कानि उदाहरणानि एव तत् सर्वं संक्षेपेण प्रस्तुतम्। साम्प्रतम् अस्य सूत्रस्य दलकृत्य विषये किञ्चित् वचः। श्रीमद्भट्टोजी दीक्षितेन अस्य सूत्रस्य व्याख्यानावसरे लिखितं गत्यादि किम्। अस्य प्रत्युदाहरणं तत्र प्रस्तुतं पाचयति ओदनं देवदत्तेन। तत्र तात्पर्यं किमस्ति गत्यादि इति किम् इत्यस्य तात्पर्यमस्ति यद् सूत्रस्य स्वरूपं स्यात् अणौ
अणिः कर्ता सणौ अणिः कर्ता सणौ एतादृशं सूत्रं स्यात् तदा सूत्रार्थो भवति कि कस्यापि धातुः अण्यन्तावस्थाया या कर्तः तस्य अण्यन्तावस्थायां कर्मसंज्ञा अनेन शास्त्रेण विधीयते। एवं अर्थे स्वीकार्ये सति वाक्यमस्ति देवदत्तः देवदत्तेन ओदनं पाचयति, किन्तु अस्य अण्यन्तावस्थाया वाक्यं भवति देवदत्तः ओदनं पचति। साम्प्रतं सूत्रस्य अर्थो भवति कस्यापि धातोः योगे अण्यन्तावस्थाया या कर्तः तस्य कर्तुः अण्यन्तावस्थायां कर्मसंज्ञा प्रकृतसूत्रेण विधीयते। एवं अर्थ स्वीकारे तु पच धातु योगे अपि अण्यन्तावस्थाया कर्ता वर्तते देवदत्तः, तस्य अण्यन्तावस्थायां कर्मसंज्ञापत्ति आगच्छति। अतः देवदत्तस्य कर्मसंज्ञापत्ति व्यावर्त्यर्थं श्रीमद्भट्टोजी दीक्षितेन गत्यादि इति किम् इति प्रश्नः कृतः। अतएव पाणिनिना अपि निर्दिष्टं यद् गत्यर्थक धातूनां प्रयोगे, बुद्ध्यर्थक धातूनां प्रयोगे, प्रत्यवसानार्थक धातूनां प्रयोगे, शब्द कर्मक धातूनां प्रयोगे, अकर्मक धातूनां प्रयोगे यह अनंतावस्थाया कर्ता तस्य कर्तुः अण्यन्तावस्थायां कर्मसंज्ञा भवति। एवं अर्थं स्वीकार्ये सति पाचयति ओदनं देवदत्तेन इत्यत्र देवदत्तस्य कर्मसंज्ञापत्तिर्नास्ति। अथ च अग्रे सिद्धान्तकौमुद्यां मूले प्रतिपादितम् अण्यन्तानां किम्। अस्य किं तात्पर्यमस्ति यद् सूत्रे अणि इति पदं न दातव् तर्हि सूत्रस्य स्वरूपं स्यात् गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणां कर्ता सणौ। एतादृशम् अर्थं स्वीकारे सति किं भविष्यति यद् अण्यन्तावस्थायाः कर्ता वर्तते तस्य तु अण्यन्तावस्थायां कर्मसंज्ञा भवत्येव, अपि तु यद् अण्यन्तावस्थायाः कर्ता वर्तते तस्यापि अण्यन्तावस्थायां कर्मसंज्ञा स्यात्। यथा मया वाक्यत्रयेण अत्र उपस्थापयामि यद् अण्यन्तावस्थाया वाक्यं वर्तते यज्ञदत्तः गच्छति, तं यज्ञदत्तं देवदत्तः गमयति। अतः अण्यन्तावस्थाया कर्ता अस्ति यज्ञदत्तः, तस्य अण्यन्तावस्थायां कर्मसंज्ञां कृत्वा देवदत्तः यज्ञदत्तं गमयति इदं वाक्यं निष्पद्यते। साम्प्रतं अण्यन्तावस्थाया वाक्यं वर्तते यद् देवदत्तः यज्ञदत्तं गमयति। अत्र अण्यन्तावस्थाया कर्ता वर्तते देवदत्तः, तं देवदत्तमपि कश्चित् अन्यः विष्णुमित्रनामकः जनः प्रेरयति गमयति। अतः साम्प्रतम् अण्यन्तानाम् इति अभावे तु अण्यन्तावस्थाया या कर्ता वर्तते देवदत्तः तस्यापि अनेन सूत्रेण कर्मसंज्ञापत्ति आगच्छेत्। तस्य कर्मसंज्ञापत्ति व्यावर्त्यर्थं देवदत्तस्य कर्मसंज्ञापत्ति व्यावर्त्यर्थं श्रीमद्भट्टोजी दीक्षितेन उतवा पाणिनिना सूत्रे अण्यन्तानाम् अणि कर्ता एतद् अर्थं कृतम्। अतः एतादृशे अर्थे स्वीकारे तु अण्यन्त अवस्थाया या कर्ता तस्य अण्यन्तावस्थायां कर्मसंज्ञा भवति। एतादृशे अर्थ स्वीकारे तु देवदत्तः यज्ञदत्तः गच्छति इत्यादि वाक्ये अण्यन्तावस्थायाः कर्ता अस्ति यज्ञदत्तः, तस्य अण्यन्तावस्थायां कर्मसंज्ञा तु भवति देवदत्तः यज्ञदत्तं गमयति, किन्तु अण्यन्तावस्थाया वाक्यमस्ति देवदत्तः यज्ञदत्तं गमयति। अत्र कर्ता वर्तते देवदत्तः, तस्य साम्प्रतं कर्मसंज्ञापत्तिर्नास्ति। अतः सूत्रे गत्यादि इति पदमपि आवश्यकम्, अण्यन्तानाम् इति अपि आवश्यकम्। एतादृशं स्वीकारे सति कुत्रापि दोषः नास्ति। साम्प्रतम् अत्रैव विरमामः। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।